पाठ प्रथम स्वास्थ्यै व धनम् विधि लिंग लकारस्य पुनरावृत्ति आज्ञार्थक प्रेरणा को विधि कहते हैं। संस्कृत भाषा में प्रार्थना, इच्छा, चाहिए, अनुमति, निमंत्रण एवं अनुरोध के अर्थ में विधि लिंग लकार का प्रयोग होता है। इसके रूप निम्न प्रकार चलते हैं, एक वचन, द्विवचन, बहुवचन। प्रथम पुरुष, एत, पठेत, एताम, पठेताम, एयुह, पठेयुह। मध्यम पुरुष, एह, पठेह, एतम, पठेतम, एत, पठेत। उत्तम पुरुष, एयम, पठेयम, एव, पठेव, एम, पठेम। अध्यापकः कक्षां प्रविशति। सर्वे छात्राः उत्थाय अध्यापकं नमन्ते। अध्यापकः छात्रान् दृष्ट्वा पृच्छति। अध्यापकः किं सर्वे छात्राः उपस्थिताः? एकः छात्रः आचार्य संजीवः न आगच्छत्। अध्यापकः किमर्थम्? अपि तस्य गृहे सर्वं कुशलम्? राजीवः न आचार्य, सः तु ऋतुज्वरेण पीडितः अस्ति, अतः विद्यालयं न आगच्छत्। अध्यापकः एतत् ज्ञात्वा दुःखम् अनुभवामि। वयं स्वास्थ्यस्य नियमानां पालनम् अवश्यं कुर्याम्। ध्रुवः आचार्य, के ते नियमाः? वयं ज्ञातुम् इच्छामः। अध्यापकः संस्कृतसाहित्ये आयुर्वेदशास्त्रस्य एकः ग्रन्थः अस्ति, तस्मिन्नेव ग्रन्थे स्वास्थ्यस्य विषये विस्तरेण वर्णितम्। प्रकाशः आचार्य, ग्रन्थस्य किं नाम अस्ति? केन च रचितः अयं ग्रन्थः? अध्यापकः अयं महान् ग्रन्थः महर्षिणा चरकेण रचितः। ग्रन्थस्य नाम चरकसंहिता अस्ति। अद्यापि चिकित्सकाः एतं ग्रन्थं ज्ञानवर्धनाय पठन्ति। स्वास्थ्यैव धनम् अस्ति। शरीरेण स्वस्थाः जनाः एव सुखम् अधिगन्तुं, पठितुं, क्रीडितुं, धनम् अर्जितुं, देशं च उन्नयितुं समर्थाः भवन्ति। अनादिका, स्वास्थ्यस्य रक्षायै वयं किं कुर्याम? अध्यापकः सर्वप्रथमं जनाः सूर्योदयात् प्राक् उत्तिष्ठेयुः। नित्यक्रियां कृत्वा व्यायामं कुर्युः। व्यायामं स्वास्थ्याय अति आवश्यकम्। स्वच्छेन जलेन स्नानं कृत्वा स्वच्छानि वस्त्राणि धारयेयुः। मुहुर्मुहुः असमये अदेशे च भोजनं न कुर्युः। पर्युषितं भोजनं कदापि न खादेयुः। ईदृशं भोजनं स्वास्थ्याय हानिकारकं भवति। सदैव स्वास्थ्यवर्धकानि खाद्यानि एव खादेयुः। रात्रौ समये एव शयनं कुर्युः।
स्वस्थ शरीराय मनसः शुद्धि अपि आवश्यकी। अतः जनाः ईश्वरं, आचार्यान्, गुरून् वृद्धान् च अर्चयेयुः। मनसः शुद्धये सदा सत्यं वदेयुः, प्रियं वदेयुः, सज्जनानां संगतिं च कुर्युः। नियमान् मा भिन्देयुः। सर्वप्राणिषु बन्धुभूताः स्युः। एतेषां नियमानां पालनं कृत्वा जनाः सदैव मनसा शरीरेण च स्वस्थाः भवितुं शक्नुवन्ति। स्वस्थैः नागरिकैः देशः अपि उन्नीयते। सर्वप्रथमं जनाः सूर्योदयात् प्राक् उत्तिष्ठेयुः। सर्वे छात्राः, अद्य वयं ज्ञानम् अविन्दाम यत् स्वास्थ्यैव धनम् अस्ति। अध्यापकः, स्वस्थाः भवेत्, आयुष्मन्तः भवेत्। स्वास्थ्यचक्रम्। विशेष, सभी धातुओं में विधि लिंग लकार के प्रत्यय लगाकर रूप बना सकते हैं, लेकिन क्रि और अस धातु के रूप भिन्न प्रकार से चलते हैं। इन्हें याद कीजिए। क्रि करना, विधि लिंग लकारः। पुरुषः एकवचनम्, द्विवचनम्, बहुवचनम्। प्रथमः पुरुषः कुर्यात्, कुर्याताम्, कुर्युः। मध्यमः पुरुषः कुर्याः, कुर्यातम्, कुर्यात्। उत्तमः पुरुषः कुर्याम्, कुर्याव, कुर्याम। अस होना विधि लिंग लकारः। पुरुषः एकवचनम्, द्विवचनम्, बहुवचनम्। प्रथमः पुरुषः स्यात्, स्याताम्, स्युः। मध्यमः पुरुषः स्याः, स्यातम्, स्यात्। उत्तमः पुरुषः स्याम, स्याव, स्याम।